जय सिया राम। आज मैं आपको हनुमान जी का बलवर्धक मंत्र बताने जा रहा हूँ। इस मंत्र का उपयोग करने से शरीर में बल बढ़ता है, शक्ति बढ़ती है, बुद्धि विद्या का विकास होता है और पढ़ाई करने वाले छात्रों के लिए काफी अच्छा है, क्योंकि बुद्धि का विकास होगा, शरीर में बल बढ़ेगा, शक्ति बढ़ेगी। जो दुर्बल व्यक्ति है उनके लिए काफी विशेष मंत्र है। इस मंत्र का प्रयोग करते रहें और इसका जाप करें। नित्य प्रति जाप करने से काफी जल्दी लाभ मिलेगा, बल बुद्धि विद्या में विकास होगा। सामान्य रूप से किसी भी कार्य को करने में इतनी जल्दी सफलताएं नहीं मिलती, कोई ना कोई रुकावट, कोई ना कोई बाधाएं आती रहती हैं। और इस मंत्र का उपयोग करते रहेंगे तो बाधाएं भी दूर होंगी। और बलवर्धक मंत्र है तो विशेष तौर पर जो दुर्बल व्यक्ति है, जिन्हें शारीरिक क्षमताएं बढ़ाना है, जिनका शरीर दुबला पतला है, तो यह इस मंत्र का उपयोग करें और दिनचर्या को सुधारें। कोई भी मंत्र हो, जब तक दिनचर्या सही नहीं होगी का लाभ नहीं मिलेगा। और मंत्र का प्रभाव तभी होगा जब दिनचर्या सही हो। सुबह प्रातः उठें, स्नान ध्यान करें और जाप करें, जिससे कि दिनचर्या सही होते ही और जप तप करने से इसका लाभ मिलना शुरू होगा। और धीरे धीरे शरीर में इस मंत्र के प्रभाव से बल बुद्धि विद्या का शरीर में प्रभाव बढ़ने लग जाएगा और बल बढ़ने लग जाएगा, शरीर बलिष्ठ होगा और व्यक्ति बलशाली होगा। इस मंत्र का आप 108 जाप कर सकते हैं। कमल गट्टे की माला से, कमल गट्टे की माला से आप इस मंत्र का 108 जाप कर सकते हैं। फिर तुलसी की माला का उपयोग भी कर सकते हैं। विशेष तौर पर अगर रुद्राक्ष हो तो यह भी अच्छा है, रुद्राक्ष की माला से भी इस मंत्र का जाप किया जा सकता है। और यदि आप कुछ जानना है, घर में कोई नेगेटिविटी या फिर कुंडली विश्लेषण करवाना हो तो आप डिस्क्रिप्शन में लिंक के माध्यम से संपर्क कर सकते हैं। यथाउचित समय में आपको सारे प्रश्नों के जवाब दिए जाएंगे। मंत्र कुछ इस प्रकार है। ओम हनुमंत जना सूनो वायुर्पुत्र महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सर्व संपन्नं सर्व दुःख विनाशकः। ओम हनुमंत जना सूनोर्वायुर्पुत्रो महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमन्न जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सर्व संपन्नं सर्व दुःख विनाशकः। ओम हनुमंत जना सूनोर्वायुर्पुत्रो महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमन्न जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सर्व संपन्नं सर्व दुःख विनाशकः। ओम हनुमंत जना सूनोर्वायुर्पुत्रो महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमन्न जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम हनुमंत जना सूनो वायुर्पुत्रः महाबलः रामेष्टः सत्व संपन्नः सर्व दुःख विनाशकः। ओम ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमन् जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमन् जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमन् जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमन् जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जना वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःख विनाशकः। ओम हनुमंत जनासूनो वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःखविनाशकः। ओम हनुमंत जनासूनुर्वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःखविनाशकः। ओम हनुमन् जनासूनो वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःखविनाशकः। ओम हनुमंत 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 जनासूनो वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःखविनाशकः। ओम हनुमंत जनासूनुर्वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःखविनाशकः। ओम हनुमन् जनासूनो वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःखविनाशकः। ओम हनुमंत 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 जनासूनो वायुर्पुत्रः महाबलः रामेष्टः सर्वसंपन्नं सर्वदुःखविनाशकः। ओम हनुमंत जनासूनुर्वायुर्पुत्रो महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःखविनाशकः। ओम हनुमन् जनासूनो वायुर्पुत्रः महाबलः रामेष्टः सत्त्वसंपन्नः सर्वदुःखविनाशकः। ओम हनुमंत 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 जनासूनो वायुर्पुत्रः।